श्री महागणाधिपतये नमः। ద్వితీయోధ్యాయం ప్రారంభం. ఈ రెండవ అధ్యాయంలో ఒక ఉవాచ 68 శ్లోకాలు మొత్తం కలిపి 69 శ్లోకాలు కలవు. ఓం అస్య శ్రీ మధ్యమ చరిత్రస్య విష్ణు ఋషి వుష్ణిక్ ఛందః श्री महालक्ष्मीर्देवता दुर्गाबीजं शाकंभरी शक्तिः वायुस्तत्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थे मध्यमचरित्रपारायणे विनियोगः ध्यानम् अक्षस्रक्परशं गदेशुगुलिशं बद्मन्धनश्कुण्डिकाम् दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नानां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ नमश्चण्डिकायै. ॐ ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषेसुराणामधिपे देवानाञ्च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिम् पुरस्कृत्य कतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तन्तजोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषाञ्चाधिकारान् सस्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थन्निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलन्तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभून्नारीव्याप्तलोकत्रयं द्विषा यदभूच्छां भवन्तेजस्तेनाजायत तन्मुखम् यां येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण च भवतु वारुणेन च जङ्घोरु नितम्बस्तेजसा भवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कुबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिडस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवाम् तां विलोक्यमुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधी
वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चाबलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकवनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हेमवान्वाहनं सिंहं रत्राणि विविधानि च ददावशून्यं सुरजापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददो तस्यै धत्तेजः पृथिवीविमाम् अन्यैरपि सुरैर्देवीभूषणैराजुधैस्तथा सम्मानिताननादोच्चैः साट्टः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्रमा पूरितन्नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च बहीधराः जयेति देवाश्च मुदा तामूचिः सिंहवाहिनीम् तुष्टुवुर्मणयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्थुरुदायुधाः आः किमेतदिति क्रोधादाभाष्यमहिषासुरः अभ्यधावत तं शब्दमसैषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयान्त्विषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालान् धनुर्ज्या निःस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैषड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानाञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुरः अयुतानां शतैषद्भिर्बाष्कलो युयुधे रणे गजवाजिसहस्रौघैरणेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युगिधिः संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युतशो रथनागहयैर्वृताः युयुधिः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युगिधुः संयुगे देव्या खड्गैः परशुपट्टिषैः केचिच्च चिक्षुपशक्तिः केचित्पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका
लीलयैव प्रतिच्छेदनयशस्त्रास्त्रवर्षिणी अनाजस्ताना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणाशतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासिपट्टिशैः नाशयन्तोऽसुरगणान् देवी शत्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्खांस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान्नकर्षयतु केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशंहताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरोघेण कृताः केचिद्रणाजिरे श्येनानुकारिणः प्राणान् मुमुचस्त्रदशार्दनाः केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणा केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुजुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघामहानद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाचयं स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्योमरारीणामसूनिव विचन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैशान्तुतुषुर्देवाः पुष्पवृष्टिभुजो दिवि श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये द्वितीयः जगदम्बार्पणमस्तु। మేము ఈ వీడియో చేయడానికి ఎంతో శ్రమించి చేయడం జరిగింది, కాబట్టి మీరు ఇచ్చే ఒక లైక్ అండ్ షేర్ మాకెంతో ముఖ్యమైనది, కాబట్టి అందరూ కూడా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మా ఛానల్కి కొత్తగా వచ్చినట్లయితే సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ధన్యవాదాలు.